श्रीनारायण कवचम् राजुवाच यया गुप्तः सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रैलोक्याबुभुजे श्रियम् भगवस्तन्ममाख्याहि वर्म नारायणात्मकम् तथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्करन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नेह्यद्भय आगते पादयोर्जानयोरुरुरुदरे ह्यद्यधोरसि मुखे शिरस्यानुपूर्वात् दोङ्कारादीन् विन्यसेत्। ॐ नमो नारायणायेति विपर्यममथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादिकारान्त अङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्ध्रिय ओङ्कारं विकारमनुमूर्धनि सकारं त्वभूर्मध्ये अकारं शिखया दिशेत् विकारं नेतयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदधान मम सर्वरक्षां नस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे दरारे चरमास्य गदेषु चाप पाषाणदधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽव्यात् त्रिविक्रमः केवत विश्वरूपः दुर्गेश्वर व्याजमुखादिषु प्रभुः पायान् नृसिंहो सुरयूथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपतस्य गर्भा रक्षत्वसौमाध्वनियज्ञकल्प स्वन्दृष्टयोनीतधरोवराः रामोद्रिकूटेष्वभिप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् ममाग्रुधर्मात्खिलात् प्रमादान् नारायणः पातु नरस्य हासात् दत्तस्वत्योगाथदयोगनाथ पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारो वतु कामदेवा ध्यर्षीर्षमां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कुर्मु हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञस्य लोकादवताञ्जनान्तात् बलोद्गणात् क्रोधवशादहीन्द्र द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायोरुकृतावतार मां केशवो गदया प्रातरभ्य गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राहण उदात्तशक्तिर्मध्यं दिने विष्णुररेन्द्रपाणिः देवो प्रहन्ने मधुग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे
निशीथ एको वतु पद्मनाभ श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरोऽव्यानुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानरतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दद्धिदन्धर्सैन्यमासु कक्षं यथा वातु सखो हुतास गदे सनिस्पर्शन विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ड्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूताग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्रे पिशासात् विप्रग्रह घोरदृष्टीन् धरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनुर्हे हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षूंसि चर्माञ्छतचन्द्रछादय द्विषात्मघूनां हर पापचक्षुषाम् यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च शरीरश्रीभ्यो दृष्टिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपाश्रिकीर्तनात् प्रयान्तु संशयं सद्यो येनः श्रेयः प्रतीपका गरुडो भगवान् स्तोत्रस्तोभछन्दोमयः प्रभु रक्षत्वशेषकृच्छेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्भ्यो हरिर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषण यथा हि भगवान्नेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवा यथैकात्म्यनुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्ति समायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वेश्वरूपैर्नः सदा सर्वत्र सर्वगः विदुक्ष दिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंह प्रहापयलोकभयं स्वनेन स्वतेजसाग्रस्त समस्ततेजा मघवन्निजमाख्यातं वर्म नारायणात्मकं विजेशस्यञ्जसा येन दंसितो सूरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्य साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कहर्हि चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहोषामरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथः स्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचनात् स्थितान्यादाय विस्मितः प्राचे सरस्वत्यां स्नात्वा धास्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धार्यति चाधृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीवामने स्तोत्रम्। कश्यप उवाच नमो नमस्तेऽखिलकारणाय
नमो नमस्तेऽखिलपालकाय नमो नमस्ते मरनायकाय नमो नमो दैत्यविनाशनाय नमो नमो भक्तजनप्रियाय नमो नमः सञ्जररञ्जिताय नमो नमो दुर्जननाशनाय नमोऽस्तु तस्मै जगदीश्वराय नमो नमः कारणवामनाय नारायणायामितविक्रमाय ससारङ्गचक्रासि गदाधराय नमोऽस्तु तस्मै पुरुषोत्तमाय नमः पयोराशिनिवासनाय नमोऽस्तु सद्धृत्कमलस्थिताय नमोऽस्तु सूर्याद्यमितप्रभाय नमो नमः पुण्यकथागताय नमो नमोऽर्केन्दुविलोचनाय नमोऽस्तु ते यज्ञफलप्रदाय नमोऽस्तु यज्ञाङ्गविराजिताय नमोऽस्तु ते सज्जनवल्लभाय नमो जगत्कारणकारणाय नमोऽस्तु शब्दादिविवर्जिताय नमोऽस्तु ते दिव्यसुखप्रदाय नमो नमो भक्तमनुगताय नमोऽस्तु ते ध्वान्तविनाशकाय नमोऽस्तु ते मन्दरधारकाय नमोऽस्तु ते यज्ञवराहनाम्ने नमो हिरण्याक्षविदारकाय नमोऽस्तु ते वामनरूपभाजे नमोऽस्तु ते सत्रकुलान्तकाय नमोऽस्तु ते रावणमर्दनाय नमोऽस्तु ते नन्दसुताग्रजाय नमस्ते कमलाकान्त नमस्ते सुखदायिने स्मृतार्तिनाशिने तुभ्यं भूयो भूयो नमो नमः यज्ञेश यज्ञविन्यास यज्ञविघ्नविनाशन यज्ञरूप यजद्रूप यज्ञाङ्कं त्वां यजाम्यहम् इति स्तुतः स देवेषु वामनो लोकपावनः उवाच प्रहसन् हर्षं वर्धयन् कश्यपस्य सः श्रीविष्णुविजयस्तोत्रम् देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्माखिलपद्मयोनिर्बभूव तं वै शरणं गता स्मः नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मस्य नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमोऽस्तु ते शत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनाम्ने नमः पुनः क्रूडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितो यं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरस्कार स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से स्वमनोहराणि त्वमेव कालाग्निहरस्य भूत्वा विश्वं स्वयं नेष्यसि चान्तकाले अतो भवान्येव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं
न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महद्विपक्वबुद्धि ऋते भवत्पादपरायणं जनं तेना गतास्मा शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोऽस्मि देवा भद्रं त्यो युष्मत्स्तोत्रेण साम्प्रतं य इदं पठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन गवां सत्सहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रैलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं तथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्करन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नेह्यद्भय आगते पादयोर्जानयोरुरुरुदरे ह्यद्यधोरसि मुखे शिरस्यानुपूर्वात् दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्यममथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादिकारान्त अङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्ध्रिय ओङ्कारं विकारमनुमूर्धनि सकारं तभूर्मध्ये अकारं शिखया दिशेत् विकारं नेतयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदधान मम सर्वरक्षां नस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे दरारिचरमास्य गदेषु चाप पाषाणदधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेश्वरव्याजमुखादिषु प्रभुः पायान् नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपतस्य गर्भा रक्षत्वसौमाध्वनियज्ञकल्प स्वन्दृष्टयोनीतधरोवराः रामोद्रिकूटेष्वविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् ममाग्रुधर्मात्खिलात् प्रमादान् नारायणः पातु नरस्य हासात् दत्तस्वत्योगाथदयोगनाथ पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवा ध्यर्षीर्ष मां पथि देवहेलनात्
देवर्षिवर्यः पुरुषार्चनान्तरात् कुर्मु हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्यात् द्वन्द्वात् भयादृशभो निर्जितात्मा यज्ञस्य लोकादवताञ्जनान्तात् बलोद्गणात् क्रोधवशादहीन्द्र द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायोरुकृतावतार मां केशवो गदया प्रातरभ्य गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राहण उदात्तशक्तिर्मध्यं दिने विष्णुररेन्द्रपाणिः देवो प्रहन्ने मधुग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभ श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरो व्यानुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानरतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्धर्सैन्यमासु कक्षं यथा वातु सखो हुतास गदे सनिस्पर्शन विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ड्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूताग्रहाश्चूर्णयचूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्रे पिशासात् विप्रग्रह घोरदृष्टीन् धरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनुर्हे हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षूंसि चर्माञ्छतचन्द्रछादय द्विषात्मघूनां हर पापचक्षुषाम् यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च शरीरश्रीभ्यो दृष्टिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपाश्रिकीर्तनात् प्रयान्तु संशयं सद्यो येनः श्रेयः प्रतीपका गरुडो भगवान् स्तोत्रस्तोभछन्दोमयः प्रभु रक्षत्वशेषकृच्छेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्भ्यो हरिर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषण यथा हि भगवान्नेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवा यथैकात्म्यनुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्ति समायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वेश्वरूपैर्नः सदा सर्वत्र सर्वगः विदुक्षदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंह प्रहापयलोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजा मघवन्निजमाख्यातं वर्म नारायणात्मकं विजेशस्यञ्जसा येन दंसितो सूरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्य साध्वसात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कहर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं
जहुषामरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथः स्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचनात् स्थितान्यादाय विस्मितः प्राचे सरस्वत्यां स्नात्वा धास्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धार्यति चाधृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीवामने स्तोत्रम्। कश्यप उवाच नमो नमस्तेऽखिलकारणाय नमो नमस्तेऽखिलपालकाय नमो नमस्ते मरनायकाय नमो नमो दैत्यविनाशनाय नमो नमो भक्तजनप्रियाय नमो नमः सञ्जररञ्जिताय नमो नमो दुर्जननाशनाय नमोऽस्तु तस्मै जगदीश्वराय नमो नमः कारणवामनाय नारायणायामितविक्रमाय ससारङ्गचक्रासि गदाधराय नमोऽस्तु तस्मै पुरुषोत्तमाय नमः पयोरासि निवासनाय नमोऽस्तु सद्धृत्कमलस्थिताय नमोऽस्तु सूर्याद्यमितप्रभाय नमो नमः पुण्यकथागताय नमो नमोऽर्केन्दुविलोचनाय नमोऽस्तु ते यज्ञफलप्रदाय नमोऽस्तु यज्ञाङ्गविराजिताय नमोऽस्तु ते सज्जनवल्लभाय नमो जगत्कारणकारणाय नमोऽस्तु शब्दादिविवर्जिताय नमोऽस्तु ते दिव्यसुखप्रदाय नमो नमो भक्तमनुगताय नमोऽस्तु ते ध्वान्तविनाशकाय नमोऽस्तु ते मन्दरधारकाय नमोऽस्तु ते यज्ञवराहनाम्ने नमो हिरण्याक्षविदारकाय नमोऽस्तु ते वामनरूपभाजे नमोऽस्तु ते सत्रकुलान्तकाय नमोऽस्तु ते रावणमर्दनाय नमोऽस्तु ते नन्दसुताग्रजाय नमस्ते कमलाकान्त नमस्ते सुखदायिने स्मृतार्तिनाशिने तुभ्यं भूयो भूयो नमो नमः। यज्ञेश यज्ञविन्यास यज्ञविघ्नविनाशन यज्ञरूप यजद्रूप यज्ञाङ्कं त्वां यजाम्यहम् इति स्तुतः स देवेषु वामनो लोकपावनः। उवाच प्रहसन् हर्षं वर्धयन् कश्यपस्य सः। श्रीविष्णुविजयस्तोत्रम्। देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकम् यन्नाभिपद्माखिलपद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मस्य नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते शत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनाम्ने नमः पुनः क्रूडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय
निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरस्कार स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से स्वमनोहराणि त्वमेव कालाग्निहरस्य भूत्वा विश्वं स्वयं नेष्यसि चान्तकाले अतो भवान्नेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महद्विपक्वबुद्धि ऋते भवत्पादपरायणं जनं तेनागतास्मा शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोऽस्मि देवा भद्रं त्यो युष्मत्स्तोत्रेण साम्प्रतं य इदं पठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन गवां सत्सहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान् नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति यया गुप्तः सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडन्निर्विनिर्जित्य त्रैलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकम् तथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्करन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नेह्यद्भय आगते पादयोर्जानयोरुरुरुदरे ह्यद्यधोरसि मुखे शिरस्यानुपूर्वात् दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्यममथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादिकारान्त अङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्ध्रिय ओङ्कारं विकारमनुमूर्धनि सकारं तभूर्मध्ये अकारं शिखयादिशेत् विकारं नेतयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदधान मम सर्वरक्षां नस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे दरारि चरमास्य गदेषु चाप पाषाणदधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्तिर्
यादो गणेभ्यो वरुणस्य पाशात् स्थले सुमायावटवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेश्वरव्याजमुखादिषु प्रभुः पायान् नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपतस्य गर्भा रक्षत्वसौमाध्वनियज्ञकल्प स्वन्दृष्टयोनीतधरुवराः रामोद्रिकूटेष्वविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् ममाग्रुधर्मात्खिलात् प्रमादान् नारायणः पातु नरस्य हासात् दत्तस्वत्योगाथदयोगनाथ पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवा ध्यर्षीर्षमां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कुर्मु हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञस्य लोकादवताञ्जनान्तात् बलोद्गणात् क्रोधवशादहीन्द्र द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायोरुकृतावतार मां केशवो गदया प्रातरभ्य गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राहण उदात्तशक्तिर्मध्यं दिने विष्णुनरेन्द्रपाणिः देवो प्रहन्ये मधुग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभ श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरो व्यानुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्धर्सैन्यमासु कक्षं यथा वातु सखो हुतास गदे सनिस्पर्शन विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ड्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूताग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्रे पिशासात् विप्रग्रह घोरदृष्टीन् धरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनुर्हे हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षूंसि चर्माञ्छतचन्द्रछादय द्विषात्मघूनां हर पापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च शरीरश्रीभ्यो दृष्टिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपाश्रिकीर्तनात् प्रयान्तु संशयं सद्यो येनः श्रेयः प्रतीपका गरुडो भगवान् स्तोत्रस्तोभछन्दोमयः प्रभु रक्षत्वशेषकृच्छेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्भ्यो हरिर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषण यथा हि भगवान्नेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवा यथैकात्म्यनुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्ति समायया तेनैव सत्यमानेन
सर्वज्ञो भगवान् हरिः पातु सर्वेष्वरूपैर्नः सदा सर्वत्र सर्वगः विदुक्ष दिक्षूर्ध्वमदः समन्ता तन्तर्बहिर्भगवान् नारसिंह प्रहापय लोकभयं स्वनेन स्वतेजसाग्रस्त समस्त तेजा मघवन्निजमाख्यातं वर्म नारायणात्मकं विजेशस्यञ्जसा येन दंसितो सूरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्य साध्वसात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यस्य कहर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहोषामरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथः स्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचनात् स्थितान्यादाय विस्मितः प्राचे सरस्वत्यां स्नात्वा धास्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाधृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् श्रीवामने स्तोत्रम् कश्यप उवाच नमो नमस्तेऽखिलकारणाय नमो नमस्तेऽखिलपालकाय नमो नमस्ते मरनायकाय नमो नमो दैत्यविनाशनाय नमो नमो भक्तजनप्रियाय नमो नमः सञ्जररञ्जिताय नमो नमो दुर्जननाशनाय नमोस्तु तस्मै जगदीश्वराय नमो नमः कारणवामनाय नारायणायामितविक्रमाय ससारङ्गचक्रासि गदाधराय नमोस्तु तस्मै पुरुषोत्तमाय नमः पयोरासि निवासनाय नमोस्तु सधृत्कमलस्थिताय नमोस्तु सूर्याद्यमितप्रभाय नमो नमः पुण्यकथागताय नमो नमोर्केन्दुविलोचनाय नमोस्तु ते यज्ञफलप्रदाय नमोस्तु यज्ञाङ्गविराजिताय नमोस्तु ते सज्जनवल्लभाय नमो जगत्कारणकारणाय नमोस्तु शब्दादिविवर्जिताय नमोस्तु ते दिव्यसुखप्रदाय नमो नमो भक्तमनुगताय नमोस्तु ते ध्वान्तविनाशकाय नमोस्तु ते मन्दरधारकाय नमोस्तु ते यज्ञवराहनाम्ने नमो हिरण्याक्षविदारकाय नमोस्तु ते वामनरूपभाजे नमोस्तु ते सत्रकुलान्तकाय नमोस्तु ते रावणमर्दनाय नमोस्तु ते नन्दसुताग्रजाय नमस्ते कमलाकान्त नमस्ते सुखदायिने स्मृतार्तिनाशिने तुभ्यं भूयो भूयो नमो नमः यज्ञेश यज्ञविन्यास यज्ञविघ्नविनाशन यज्ञरूप यजद्रूप यज्ञाङ्कं त्वां यजाम्यहम् इति स्तुतः स देवेषु वामनो लोकपावनः उवाच प्रहसन् हर्षं वर्धयन् कश्यपस्य सः श्रीविष्णुविजयस्तोत्रम्
देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्माखिलपद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मस्य नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते शत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनाम्ने नमः पुनः क्रूडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितो यं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरस्कार स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से स्वमनोहराणि त्वमेव कालाग्निहरस्व भूत्वा विश्वं स्वयं निश्यसि चान्तकाले अतो भवान्येव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महद्विपक्वबुद्धि ऋते भवत्पादपरायणं जनं तेनागतास्मा शरणं शरण्यं। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोऽस्मि देवा भद्रं युष्मत्स्तोत्रेण साम्प्रतं य इदं पठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन। गवां सत्सहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रैलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं तथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्करन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नेह्यद्भय आगते पादयोर्जानयोरुरुरुदरे ह्यद्यधोरसि मुखे शिरस्यानुपूर्वात् दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्यममथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादिकारान्त
अङ्गुल्यङ्गुष्टपर्वसु नसेद्ध्रिय ओङ्कारं विकारमनुमूर्धनि सकारं तभूर्मध्ये अकारं शिखया दिशेत् विकारं नेतयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विदधान मम सर्वरक्षां नस्ताङ्घ्रिपद्मः पथगेन्द्रपृष्ठे दरारे चरमास्य गदेषु चाप पाषाणदधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेश्वरव्याजमुखादिषु प्रभुः पायान् नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपतस्य गर्भा रक्षत्वसौमाध्वनियज्ञकल्प स्वन्दृष्टयोनीतधरो वराह रामोद्रिकूटेष्वविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् ममाग्रुधर्मात्खिलात् प्रमादान् नारायणः पातु नरस्य हासात् दत्तस्वत्योगाथदयोगनाथ पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवा ध्यर्षीर्षमां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कुर्मु हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञस्य लोकादवताञ्जनान्तात् बलोद्गणात् क्रोधवशादहीन्द्र द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायोरुकृतावतार मां केशवो गदया प्रातरभ्य गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राहण उदात्तशक्तिर्मध्यं दिने विष्णुनरेन्द्रपाणिः देवो प्रहन्ने मधुग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभ श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरो व्यानुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानरतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्धर्सैन्यमासु कक्षं यथा वातु सखो हुतास गदे सनिस्पर्शन विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ड्यजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूताग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्रे पिशासात् विप्रग्रह घोरदृष्टीन् धरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनुर्हि हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षूंसि चर्माञ्छतचन्द्रछादय द्विषात्मघूनां हर पापचक्षुषाम् यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च
शरीरश्रेभ्यो दृष्टिभ्यो भूतेभ्योऽभ्य एव च सर्वाण्येतानि भगवान् नामरूपाश्रिकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपका गरुडो भगवान् स्तोत्रस्तोभछन्दोमयः प्रभु रक्षत्वशेषकृच्छेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्भ्यो हरिर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषण यथा हि भगवान्नेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवा यथैकात्म्यनुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्ति समायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वेश्वरूपैर्नः सदा सर्वत्र सर्वगः विदुक्षदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंह प्रहापयलोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजा मघवन्निजमाख्यातं वर्म नारायणात्मकं विजेशस्यञ्जसा येन दंसितो सूरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्य साध्वसात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कहर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहुषामरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथः स्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचनात् स्थितान्यादाय विस्मितः प्राचे सरस्वत्यां स्नात्वा धास्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाधृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् श्रीवामने स्तोत्रम् कश्यप उवाच नमो नमस्तेऽखिलकारणाय नमो नमस्तेऽखिलपालकाय नमो नमस्ते मरनायकाय नमो नमो दैत्यविनाशनाय नमो नमो भक्तजनप्रियाय नमो नमः सञ्जररञ्जिताय नमो नमो दुर्जननाशनाय नमोस्तु तस्मै जगदीश्वराय नमो नमः कारणवामनाय नारायणायामितविक्रमाय ससारङ्गचक्रासि गदाधराय नमोस्तु तस्मै पुरुषोत्तमाय नमः पयोरासि निवासनाय नमोस्तु सधृत्कमलस्थिताय नमोस्तु सूर्याद्यमितप्रभाय नमो नमः पुण्यकथागताय नमो नमोऽर्केन्दुविलोचनाय नमोस्तु ते यज्ञफलप्रदाय नमोस्तु यज्ञाङ्गविराजिताय नमोस्तु ते सज्जनवल्लभाय नमो जगत्कारणकारणाय नमोस्तु शब्दादिविवर्जिताय नमोस्तु ते दिव्यसुखप्रदाय नमो नमो भक्तमनुगताय नमोस्तु ते ध्वान्तविनाशकाय
नमोऽस्तु ते मन्दरधारकाय नमोऽस्तु ते यज्ञवराहनाम्ने नमो हिरण्याक्षविदारकाय नमोऽस्तु ते वामनरूपभाजे नमोऽस्तु ते सत्रकुलान्तकाय नमोऽस्तु ते रावणमर्दनाय नमोऽस्तु ते नन्दसुताग्रजाय नमस्ते कमलाकान्त नमस्ते सुखदायिने स्मृतार्तिनाशिने तुभ्यं भूयो भूयो नमो नमः। यज्ञेश यज्ञविन्यास यज्ञविघ्नविनाशन यज्ञरूप यजद्रूप यज्ञाङ्कं त्वां यजाम्यहम् इति स्तुतः स देवेषु वामनो लोकपावनः। उवाच प्रहसन् हर्षं वर्धयन् कश्यपस्य सः श्रीविष्णुविजयस्तोत्रम् देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्माखिलपद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मस्य नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते शत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनाम्ने नमः पुनः क्रूडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितो यं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किललोकपालान् संहेलया चैव तिरस्कार स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से स्वमनोहराणि त्वमेव कालाग्निहरस्य भूत्वा विश्वं स्वयं नेष्यसि चान्तकाले अतो भवान्नेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महद्विपक्वबुद्धि ऋते भवत्पादपरायणं जनं तेनागतास्मा शरणं शरण्यं व्यास उवाच। ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोऽस्मि देवा भद्रं त्यो युष्मत्स्तोत्रेण साम्प्रतं य इदं पठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन गवां सत्सहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान् नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति।